वचने वर्तने क्वापि विचारे लेखने तथा कठोरतां भजेन्नैव जनः कोऽपि कदाचन सेवां मातुः पितुः कुर्याद् गृहे सत्सङ्गमाश्रितः प्रतिदिनं नमस्कारं तत्पादेषु निवेदयेत् श्वशुरः पितृवत्सेव्यो वद्वा श्वश्रुश्च मातृवत् स्वपुत्री वत्स्नुषा पाल्या श्वश्र्वापि श्वशुरेण च सम्पाल्याः पुत्रपुत्र्यश्च सत्सङ्गशिक्षणादिना अन्ये सम्बन्धिनः सेव्या यथाशक्ति च भावतः गृहे हि मधुरां वाणीं वदेद्वाचं त्यजेत् कटुम् कमपि पीडितं नैव प्रकुर्याद्मलिनाशयात् मिलित्वा भोजनं कार्यं गृहस्थैः स्वगृहे मुदा अतिथिर्हि यथाशक्ति सम्भाव्य आगतो गृहं मरणादिप्रसङ्गेषु कथाभजनकीर्तनम् कार्यं विशेषतः स्मार्यो ह्यक्षरपुरुषोत्तमः पुत्री पुत्रात्मिका स्वस्य संस्कार्या सन्ततिः सदा सत्सङ्गदिव्यसिद्धान्तैः सदाचारैश्च सद्गुणैः सत्सङ्गशास्त्रपाठाद्यैर्गर्भस्थामेव सन्ततिम् संस्कुर्यात् पूरयेन्निष्ठामक्षरपुरुषोत्तमे कुदृष्ट्या पुरुषैर्नैव स्त्रियो दृश्याः कदाचन एवमेव कुदृष्ट्या च स्त्रीभिर्दृश्या न पुरुषाः।